नमो भगवते रुद्राय ओम् नमस्ते रुद्रमण्यव उतोत इशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात त इषुः शिवतमा शिवम् बभूव ते धनुः शिवा शरव्यायातवत या नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभि चाकशीः यामिषुम् गिरिशन्तास्तेऽभि जगत। शिवाङ्गिरित्रताम् कुरु माहि पुरुषम् जगत् शिवे च सात्वा गिरिशाच्छा वदामसे यथा नः सर्वमि जगद यक्ष्मगुम् सुमना असत् अध्यवोचदधिवक्ता प्रथम आत्मलिङ्गम् भजोरे अद्भुतलिङ्गम् भजो रे आत्मलिङ्गम् కైలాసంలో సాక్షాత్ ఆది దేవతలైనటువంటి శివ పార్వతులను దర్శించుకుంటే ఏ పుణ్య ఫలితం అయితే వస్తుందో దానికి సరి సమానమైనటువంటి ఫలితాన్ని పొందేటువంటి లింగ రూపాన్ని నాకు ప్రసాదించు అని వేడుకుంటాడు బాణాసురుడు शिवाय नमः शिव शिवाय नमः शिव शिवाय नमो नमः शिवाय शिव शिवाय नमः शिव शिवाय नमो नमः शिवाय शिवाय नमः शिव शिवाय नमः शिव शिवाय नमो विषण अभिरा संस्मो येतव ये मिश् भुवना सर्वा सहृत्व अग्निर्मा देव सुधा नक्षत्रहार दर्शाया जन्म नक्षत्र नाम नक्षत्र वशा ये ये दोषमुलुन्ना